श्रीमहालक्ष्मी अष्टकं शुक्लां वरिधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्त हे नमस्ते हस्तु महामाये श्रीपीठेसुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तु ते नमस्ते गरुडारूढे डोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्ट भयङ्करि सर्वदुःख हरे देवि महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देवि भक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तु ते आद्यन्तरहिते देवि आद्यशक्तिमहेश्वरी योगन्ये योगसम्भूते महालक्ष्मी नमोऽस्तुते शूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरी सर्वपापहरे देवी महालक्ष्मी नमोस्तुते पद्मास्तनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातः महालक्ष्मी नमोऽस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्तिते जगन्मातः महालक्ष्मीनमोऽस्तु ते महालक्ष्मीष्टकस्तोत्रं यः पटे भक्तिमान्नरः सर्वसिद्धिममाप्नोतिं राज्यं प्राप्नोति सर्वदा एककाले पटे नित्यं महापापविनाशनं दिव्यकाले यः नित्यं धनधान्यसमन्वितः त्रिकाले यः नित्यं महाशत्रुः विनाशनं महालक्ष्मीर्भवे नित्यं वरदा शुभा ॐ शान्ति शान्ति शान्तिः